नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। केरळ सर्वकार पर्यवेक्षक निगम संघस्य KSRTC बस् यानेषु जून मासस्य 15 दिनात् आरभ्य 3 क्लीब यात्रिकाः प्रायभेदं विना निःशुल्करूपेण यात्रां कर्तुं शक्नुवन्ति इति मुख्यमंत्री श्री VD सतीशन् महोदयः न्यवेदयत्। एतं विषयमधिकृत्य राज्यमन्त्रिमण्डल अधिवेशनम् अङ्गीकारमदात् अस्याः पद्धत्याः नाम प्रियदर्शिनी इति च श्री VD सतीशन् महोदयः विशदीकरोति स्म। साधारण KSRTC बस् यानेषु एव प्रथमतया पद्धतिः प्रख्यापयति स्म। एतदर्थं केरळसर्वकारस्य प्रतिमासं 7 कोटि रूप्यकाणि प्रतिवर्षं 80 कोटि रूप्यकाणि च अधिकवित्तबाध्यता आगच्छेत्। KSRTC संघस्य एतद्वारा समापन्नं सञ्चितवित्तनष्टं सर्वकारः दास्यति इति च सः प्रस्तौति स्म। CPM दलस्य अनन्तपुरी जिल्ला प्रधान कार्यदर्शी स्थाने श्री V जोय् MLA चितः अस्ति। द्वितीयवारमेव जिल्ला कार्यदर्शी स्थाने अस्य नाम CPM दल राज्य नेतृत्वं परिगणयति। भूतपूर्वमन्त्रिणः कनिष्ठनेतुश्च श्री V शिवन्कुट्टी महोदयस्य प्रतिषेधं विगणय्य एव एषः निर्णयः करोति स्म। विधानसभा सामाजिकः इत्यतः दलस्य नेतृत्वाने न नियोजयेत् इति CPM दलस्य साधारण निर्णयं विरुद्ध्य एव अस्य चयनं। वर्कला विधानसभा मण्डले मत्सररङ्गे आगते समये जिल्ला कार्यदर्शिनः अस्य स्थाने तत्काल उत्तरदायित्वं श्री AA रही महोदयाय दत्तवान् आसीत्। मण्डलात् जितः सः पुनरपि कार्यदर्शी स्थानम् अलभत च। CPM दल राज्य कार्यदर्शिनः श्री MV गोविन्दन् महोदयस्य सान्निध्ये एव एषः निर्णयः अजायत। अस्मिन् विषये श्री V शिवन्कुट्टी महोदयस्य स्वस्य असन्तुष्टिं प्राकटयत् च। धन्यवादः।